गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं
मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते।
गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं
मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते।
गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं
मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते। गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं। मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते।
गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते गणेशं वदेत्तं स्मरेत् सर्वकार्ये स्मरन् सन्मुखं ज्ञानदं सर्वसिद्धिं मनश्चिन्तितं कार्यमेवेषु सिद्धे नमो बुद्धिकान्तं गणेशं नमस्ते।